ब्रह्मणा वीर्यावता ब्रह्मणा वीर्यावता ब्रह्मणा वीर्यावता ब्रह्मणा वीर्यावता ब्रह्मणा वीर्यावता शिवानः प्रतिशोदिशः शिवानः प्रतिशोदिशः शिवानः प्रतिशोदिशः शिवानः प्रतिशोदिशः शिवानः प्रतिशोदिशः तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः सोमपा असोमपा इति निगतव्याख्याताः सोमपा असोमपा इति निगतव्याख्याताः सोमपा असोमपा इति निगतव्याख्याताः सोमपा असोमपा इति निगतव्याख्याताः